शांति ये सर्प्योभ्य महाजनेभ्योभ्यं श्री सर्पराजाय नमः श्री कोत्तूर सुब्बरायुड समिताभ्यो नमः ओम सहस्र शीर्षाभ्यहं सहस्राक्ष सहस्रपात् स भूमिं सतर्त्वाम् अत्यदिष्ट दिशांगलं पुरुषे वेदं सर्वं यद्भूतमिच्छवभ्यं उदामृतस्यैचानः यदन्येनाद्रोहते एतावानस्य महिमाम् अतो ध्यायागुच्च पुरुषः आदोस्यः भवात्मनः तस्माद् विराडध्यायिताम् विराजो पुरुषः स जातोऽतिरिषिता पश्चात् भूमिमतपरः यत्पुरुषेण हविषां देवाय यज्ञतन्वानः अपद्दर्पुरुषे पशु तं यज्ञपशु प्रोक्षन्न श्री सुब्बरायुडसन्ताभ्यो नमः ओम जो बाबुष्णो वेद जवान् प्रतिवान् या एवं वेद यो पारायतनं वेद आयतनवान् भवति पर्जन्योरायतनम् आयतनवान् भवति ओम हिरण्यमात्रे मदपूर्णदेहदा ब्रह्मणपहारति एकदा इष्टदा साम्प्रसविष्टे महानिराजनम् आनन्दकर्पूरनीराजनम् श्री सुब्बरायुडसन्ताभ्यो नमः ओम शांति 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 అయిపోయింది పట్టిన ओम शांति పెట్టిన సంజయ్ ओम शांति